स्वायम्भुवो मनुरधो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमाभशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके। स्वायम्भुवः मनुः अद जनसर्गशीलः दृष्ट्वा महीम् असमये सलिले निमग्नां स्रष्टारम् आव शरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके। कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयम्भूरम्भोरुहाक्ष तव पादयुगं व्यजिन्धीत्। कष्टं प्रजाः सृजति मयि अवनिः निमग्ना स्थानं सरोजभव कल्पय तद् प्रजानाम् इति एवं एषः कथितः मनुना स्वयम्भूः अम्बोरुहाक्ष तव पादयुगं व्यजिन्धीत्। हा हा विभो जलमहं न्यबिबं पुरस्तादद्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यदोऽस्या नासापुडात् समभव शिशुकोलरूपी। हा हा विभो जलम् अहं नेबिबं पुरस्ताद् अद्यापि मज्जति महि किम् अहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यदः अस्य नासापुडाद् समभवः शिशुकोलरूपी। अङ्गुष्टमात्रवभुरुत्पतितः पुरस्तात् भूयोदकुम्भिसदृश समजृम्भदास्त्वम् अभ्रे तदाविदमुदीक्ष्य भवन्तमुच्चैर्विस्मेरतां विधिरगात् सहसूनुभिस्वै। अङ्गुष्टमात्रवभुः उत्पतितः पुरस्ताद् भूयः अद कुम्भिसदृशः समजृम्भदाः त्वम् अभ्रे तदाविदम् उदीक्ष्य भवन्तम् उच्चैः विस्मेरतां विधिः अगाद् सह सूनिभिः स्वैः। कोसावचिन्त्य महिमा किडिरुत्थितो मे नासापुडात् किमु भवेदजिदस्य माया इत्थं विचिन्तयति दादरि शैलमात्रा सद्यो भवन् किल जगर्जितघोरघोरम्। कः असौ अचिन्त्य महिमा किडिः उत्थितः मे नासापुडाद् किमु भवेद् अजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यः भवन् किल जगर्जित घोरघोरम्। तं ते निनादमुपकर्ण्य जनस्तबस्ता
सत्यस्तेदाश्च मुनयो नुनुवोर्भवन्तम् तत्स्तोत्रहर्षुलमना परिणद्य भूय स्तोयाशयं विपुलमूर्तिरवादरस्त्वम् तं ते निनादम् उपकर्ण्य जनः तपस्ताः सत्यस्थिताः च मुनयः नुनुवुः भवन्तम् तद् स्तोत्रहर्षुलमनाः परिणद्य भूयः स्तोयाशयं विपुलमूर्तिः अवातरः त्वम् ऊर्ध्वप्रसारि परिधूम्रविदूदरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरघोणा तूर्णप्रदीर्णजलदपरिपूर्णदक्ष्णा स्तोत्योन्मुनेन् शिशिरयन्नवतेरिदत्वम् ऊर्ध्वः प्रसारि परिधूम्रविदूदरोमा प्रोक्षिप्तवालधिः अवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलदः परिपूर्णदक्ष्णा स्तोत्रॄन् मुनीन् शिशिरयन् अवतेरिदत्वम् अन्तर्जलं तदनुसङ्कुलनक्रचक्रम् भ्राम्यतिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तानागम्बयन् वसुमतीमगवेशयस्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्य तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमतीम् अगवेशयः त्वम् दृष्ट्वा ददैत्यहदकेन रसातलान्ते संवेशितां क्लडिदिकूडकिडीर्विभो त्वम् आपादुकानविगणय्य सुरारिगेडान् दंष्ट्राङ्गुरेण वसुधामददा सलीलम् दृष्ट्वा अद दैत्यहदकेन रसातलान्ते संवेशितां स्क्लडिदि कूडकिडिः विभो त्वम् आपातुकान् अविगणय्य सुरारिगेडान् दंष्ट्राङ्गुरेण दंष्ट्र अङ्गुरेण वसुधाम् अददाह सलीलम् अभ्युद्धरन्नतदरां दशनाग्रलग्न मुस्ताङ्गुराङ्गिद इवादिगपीवरात्मा उद्धूतघोरसलिलाजलधेरुदञ्जन् क्रीडावराहवभुरीश्वर पाहि रोगाद् अभ्युद्धरन् अद धरां दशनाग्रलग्न मुस्ताङ्गुराङ्गिद इव अधिगपीवरात्मा उद्धूतघोरसलिलाद् जलदेहे उदञ्जन् क्रीडावराहवभुः ईश्वर पाहि रोगाद्